वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य लघुशब्देन्दुशेखरे शब्दाधिकारे अजन्तभागे जराया जरसंयतरस्याम् इत्यारभ्य पद्दन्नो मास् इति सूत्रपर्यन्तं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति सन्निपात परिभाषा प्रवृत्तौ यत्र प्रवृत्ति योग्यता वर्तते तत्रैव सन्निपात परिभाषा प्रवर्तते इति पूर्वमुक्तम्। स च नियमः नाश्रीयते किन्तु पूर्वविप्रतिषेधेन विभक्त्यादेशाः इति सिद्धान्तितः। द्वितीयः अंशः द्वितीय परेतु इत्यादिना परमसिद्धान्तः उक्तः। न केवलं पूर्वविप्रतिषेधेन विभक्त्यादेशाः किन्तु विभक्ति संबंधी कार्याणि सर्वाण्यपि प्रवर्तन्ते इति। तृतीयः अंशः पद्दन्नो मास् इति सूत्रम्। तत्र अन्यतरस्याम् इति पदस्य अनुवृत्तिः अस्ति वा न वा इति विचारः। चतुर्थः अंशः परेतु मते अन्यतरस्याम् इत्यस्य अनुवृत्तिः नास्ति इति। पदादीनि आदेशाः न भवन्ति, पदादयः आदेशाः न किन्तु पदादीनि प्रकृत्यन्तराणि इति सिद्धान्तः। ततः सुडनपुंसकस्य स्वादिश्व सर्वनामस्थाने यचिभम् एतेषां सूत्राणां व्याख्यानम्। अन्तिमः अंशः आकडारादेका संज्ञा इति। आकडाराधिकारे एकस्य एका संज्ञा या परा भवति अनवकाशा भवति इति। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः सन्निपातलक्षणविधि प्रवृत्तिं विना यत्र तद्विघातविधेः प्रवृत्ति योग्यता न भवति तत्रैव सन्निपात परिभाषायाः प्रवृत्तिः इति पूर्वमुक्तं तत् निरस्तं, तत् नाश्रीयते। एवञ्च पूर्वविप्रतिषेधेन विभक्त्यादेशानां पूर्वं प्रवृत्तिः इति सिद्धान्तः। उभयं जराया जरसंयतरस्याम् इति सूत्रस्थ भाष्यात् लभ्यते। नाम प्रवृत्ति योग्यता न भवति तत्रैव सन्निपात परिभाषायाः प्रवृत्तिः इति यत् वर्तते वचनं तत् नाश्रीयते इत्यपि भाष्य प्रामाण्यात् भाष्यात् लभ्यते। परेतु जरसादेशात् विभक्ति संबंधी कार्यमात्रं पूर्वविप्रतिषेधेन इति अयं परमसिद्धान्तः। ततः पद्दन्नो मास् हृन्निशसन् योषन् दोषन् तत्र पदादिभिः आदेशैः पादादयः स्थानिनः आक्षिप्यन्ते। अत्र अन्यतरस्याम् इति पदम् अनुवर्तते इति एकं मतम्। पदादीनि प्रकृत्यन्तराणि इति परेतु मतम्। सुडनपुंसकस्य अनुपुंसकस्य अत्र पर्युदासः प्रसज्य प्रतिषेधोऽपि। पर्युदासवत् प्रसज्य प्रतिषेधोऽपि अत्र युज्यते। स्वादिश्व सर्वनामस्थाने आदिशब्देन व्याख्यानात् कबन्तानां ग्रहणम्। यचिभम् तत्र दतः दता जस्त्वं प्रसज्येत इति शङ्का कृता, तस्याः समाधानमुक्तम्। आकडारादेका संज्ञा तत्र अवधिः का इत्युक्तौ प्राक्कडारात् इति अवधिः भवितुं नार्हति। यदि तस्यैव अवधित्वं तर्हि तत्पुरुषोद्विगुश्च
తత్పురుషः ద్విగుశ్చ ఇతి లింగాత్ ప్రాక్కడారాత్ ఇతే ఇత్యస్య అవధిత్వం నాస్తి పాఠ్యాంశే వివ్రియతే. తత్ర ఏవకార లాభः ఏవం యా పరా అనవకాశా చ తస్యైవ ఏకస్య ఏకైవ సంజ్ఞా ఇది ఏకైవ ఏవకారः కథం లభ్యతే ఇతి. ఆకడారీయ సంజ్ఞాసు యథోద్దేశపక్ష ఏవ ఇది సిద్ధాంతః. సన్నిపాత లక్షణ విధి ప్రవృత్తిం వినా యత్ర తద్విఘాత విధేః ప్రవృత్తి యోగ్యతా న భవతి తత్రైవ సన్నిపాత పరిభాషాయాః ప్రవృత్తిః ఇతి కైశ్చిదుక్తం. సన్నిపాత లక్షణ విధి ప్రవృత్తిం వినా అర్థాత్ కశ్చన సన్నిపాతః తాదృశ సన్నిపాత లక్షణ విధి ప్రవృత్తిం వినా తద్విఘాత విధేః ప్రవృత్తి యోగ్యతా న భవతి అర్థాత్ సన్నిపాత లక్షణ విధి ప్రవృత్తిం వినైవ తద్విఘాత విధేః ప్రవృత్తి యోగ్యతా వర్తతే అర్థాత్ యథా కథంచిత్ నిమిత్తాంతరం ఆశ్రిత్య తత్కార్యం ప్రవర్తతే తర్హి తత్ర సన్నిపాత పరిభాషాయాః ప్రవృత్తిః న భవతి ఇది కైశ్చిదుక్తం. అయం నియమః నాశ్రీయతే ఏతత్ భాష్యారూఢం. ఏవం పూర్వ విప్రతిషేధేన విభక్త్యాదేశానాం పూర్వం ప్రవృత్తిః ఇది కిల పూర్వముక్తం. ఏతదుభయం జరాయా జరసంయతరస్యాం ఇది సూత్రే భాష్యే ధ్వనితం వర్తతే. పూర్వపక్షి శంకాం కరోతి అతి జర సంపశ్య లుక్ కస్మాన్న భవతి ఇతి. అతి జర సంపశ్య ఇత్యత్ర లుక్ కస్మాన్న భవతి అం సుప్రత్యయస్య అం అమః లుక్ స్వోర్ నపుంసకాత్ లుక్ కస్మాన్న భవతి ఇతి ఆక్షేపः కృతः. తర్హి పరేణ సహ కిం వదతి పరః యథా ప్రథమైకవచనేపి సుప్రత్యయస్య ఆక్షేపకస్య పక్షే కిం ద్వితీయైకవచనం. ఇదానీం పరః సమాదధాతి ప్రశ్నముఖేన ప్రథమైకవచనేపి సోః అం కృతః కిల అతి జర సంతిష్ఠతి అతి జర సంపశ్య ద్వితీయైకవచనాంతం అతి జర సంతిష్ఠతి అతి జర సంకులం తిష్ఠతి ప్రథమైకవచనం. అత్ర అమః లుక్ కుతో న భవతి ఇతి పరేణ శంకా కృత. పూర్వపక్షినా ఉక్తం ప్రథమైకవచనే అంభావ అనంతరమేవ జరసాదేశः జరస్కృతः అతిజర అం అంభావోత్తరం జరస్కర్తవ్యः జరసి కృతే సన్నిపాత పరిభాషయా లుక్ న భవతి ఇది ఏకం సమాధానం ఉక్తం. యద్వా అంభావః ప్రథమతః భవతు అతి జర అం అంభావే కృతే సన్నిపాత పరిభాషయా న జరస్ ఇది పాఠభేదేన విశేషः ఉక్తः కేన పూర్వపక్షిణ. తదనీం పరః వర్తతే అన్యః పరేణ సన్నిపాత పరిభాషయా న జరస్ ఇది భవతా ఉచ్యతే. యది తథా ఉచ్యతే తర్హి తదనీం అతి జరసే అతి జరసా ఇత్యత్ర న ప్రాప్నోతి. జరసాదేశः తత్ర సన్నిపాత పరిభాషయా న జరస్ ఇత్యుక్తం. అత్రాపి అతి జరసైః అత్రాపి జరసాదేశः న ప్రాప్నోతి. కుత్ర ద్వితీయైకవచనాదౌ శంకా కృత. తదనీం పూర్వపక్షిణా కిముక్తం ఇష్టమేవ ఏతత్ అతి జరం అతి జరైః ఇత్యుక్తం. అతి జరం తదేవ ఇష్టం ఇష్టమేవ ఏతత్ అతి జరం అతి జరైరితి భవితవ్యం ఇతి సమాహితం. సన్నిపాత పరిభాషయా జరసః అప్రాప్తిః ఇష్ట ఏవ జరస్మాస్తు అతి జరం
तदेव इष्टम् इति तस्य अभिप्रायः। अर्थात् अत्र अतिजर सु अंभावः कृतः। अंभावे अंभावः कथं कृतः? अदन्तसन्निपातं निमित्तीकृत्य अंभावः कृतः। अंभावे कृते सन्निपात परिभाषया न जरस् इति द्वितीयपाठः युक्तः किल। प्रथमपाठः अन्यथा वर्तते, द्वितीयपाठः प्रकृते युज्यते। यदि प्रथमपाठः कथमस्ति? जरसि कृते सन्निपात परिभाषया न लुक् इति किल प्रथमपाठः। यदि प्रथमपाठः स्वीक्रियेत तर्हि लुकः प्रथमैकवचने सन्निपात न्यायेन अभावे उपपादिते, लुकः प्रथमैकवचने सन्निपात न्यायेन अभावः उपपादितः, तदानीं द्वितीयैकवचनेपि तुल्ययुक्त्या नाम सन्निपात परिभाषया लुकः अप्राप्तिः, लुकः प्राप्तिरेव नास्ति। प्रथमैकवचने यथा भवता लुग् अभावः उपपादितः, तुल्ययुक्त्या सन्निपात न्यायेनैव लुग् अभावः सिद्ध्यति, तदानीं लुकः अप्राप्तौ जरसि कृते सन्निपात परिभाषया न लुक् इति विशेषोक्तिः असंगता स्यात्। विभक्त्यादेशेभ्यः परत्वात् जरस् इति यदि प्राचीनमतम् अंगीक्रियेत तर्हि स्त्रियां जराशब्दस्य विभक्त्यादेशात् पूर्वं परत्वात् जरस्, तदानीं आबन्तादङ्गात् परत्वं नास्ति, जरस् हलन्तः भवति। याडापः इत्यादीनां प्रवृत्तिरेव नास्ति, आकार प्रश्लेषेण तद्वारणम् असंगतं स्यात्। आकार प्रश्लेषः मास्तु तथा वक्तुं न शक्यते, अन्यत्र आकार प्रश्लेषेण वारणम् अपेक्ष्यते। कुत्र? अति खट्वः खट्वामतिक्रान्तः गोस्त्रियोरुपसर्जनस्य ह्रस्वः कृतः, तत्र याडादिवारणाय आकार प्रश्लेषः आवश्यकः इत्याहुः इति परेतु इति मतम्। पूर्व विप्रतिषेधेन विप्रतिषेधाः इति किल एतावत् पर्यन्तम् उपपादितम्, इत्याहुः इति किल उपपादितम्। परन्तु इदानीं परमसिद्धान्तः उच्यते। जरसादेशात् पूर्व विप्रतिषेधेन विभक्त्यादेशाः, नाम न केवलं विभक्त्यादेशाः, विभक्ति संबंधि कार्यमात्रं पूर्व विप्रतिषेधेन अयं परम सिद्धान्तः इति नागेशस्य आशयः। न केवलं विभक्त्यादेशाः किन्तु विभक्ति संबंधि कार्यं यद्यद्वर्तते तत्सर्वं पूर्व विप्रतिषेधेन। कथं? जराणां जरा शब्दः षष्ठी बहुवचनम् आम् प्रत्ययः विभक्ति संबंधि कार्यस्य नुटः यदि पूर्वं प्रवृत्तिः, नाम विभक्ति संबंधि कार्यं पूर्व विप्रतिषेधेन पूर्वं प्रवर्तते इति सिद्धान्तः। अतः पूर्वं प्रवृत्तौ जरसः अभावः जराणाम् इति रूपं सिद्ध्यति। एवं विभक्ति संबंधि कार्यस्य पूर्वं प्रवृत्तेः स्वीकारादेव ज्ञापग्रहणे अदीर्घः न स्थानिवत् जरसादेशस्य स्थानिवत्व प्रतिषेधः वार्तिककृतः नारब्धः। कुतः नारब्धः इत्युक्तौ प्रथमतः जरसादेशस्य प्राप्तिः नास्ति, किं प्रवर्तते? विभक्ति संबंधि कार्यं प्रवर्तते। एवञ्च यदि जरसादेशः तर्हि जरसादेशस्य यथा ज्ञापग्रहणे अदीर्घः न स्थानिवत् तद्वत् जरसादेशस्यापि स्थानिवत्व प्रतिषेधः आरम्भणीयः। तथा नारब्धः तेन किं ज्ञायते? पूर्व विप्रतिषेधेन जरसादेशात् पूर्वं विभक्ति संबंधि कार्यं
प्रवर्तते इति ज्ञायते। विभक्त्यादेशेभ्यः परत्वात् जरस् यदि स्वीक्रियेत तर्हि तस्य स्थानिवत्वेन आबन्तत्वात् तत्प्रयुक्तस्य याडादिकार्यस्य वारणाय किं वक्तव्यं? जरसः स्थानिवत्व प्रतिषेधः कर्तव्यः स्यात्। परन्तु तत्तु न कृतम्। पूर्व विप्रतिषेधाश्रयणे पूर्वं विभक्ति संबंधी कार्यं प्रवर्तते, ततः सन्निपात परिभाषया जरसादेशस्य अप्रवृत्त्या स्थानिवत्व प्रतिषेधस्य आवश्यकता नास्ति। अतः पूर्व प्रतिषेधेन विभक्ति संबंधी कार्यं प्रवर्तते इति सिद्धम्। वृत्तिकारः तस्यापि प्रामाण्यं प्रदर्शयति। निर्जरा ट इनातोः कृतयोः इना टा इत्यत्र इना ङसि इत्यत्र आत् सन्निपात परिभाषायाः अनित्यत्वम् आश्रित्य जरसादेशे कृते निर्जरसिन निर्जरसात् इति रूपे तेन उक्तं वृत्तिकारेण, न तु निर्जरसा निर्जरसः इति केचित् इत्युक्तवान् वृत्तिकारः। भिसि निर्जरसैः तथा निर्जरस्य इति एतस्य भाष्य विरुद्धं कुतः? सन्निपात परिभाषायाः अनित्यत्वाश्रयणे भाष्यकारैः किमुक्तं? पूर्वमपि एकवारं प्रतिपादितं वर्तते। इनातोः इकार दीर्घोच्चारण प्रत्याख्यानपर भाष्य विरोधः अनित्यत्वाश्रयणं न युक्तम्। इनातोः तत्र इन इकारः नादेशः भवतु, केवलं दीर्घोच्चारणम् आत् इति मास्तु अत् इति। एवञ्च इनातोः इकार दीर्घोच्चारण प्रत्याख्यान भाष्य विरोधात् सन्निपात परिभाषायाः अनित्यत्वाश्रयणे मानं नास्ति इति सिद्धम्। पद्दन्नोमास् इति सूत्रस्य व्याख्यानम्। पद्दन्नोमास् एते सर्वेपि आदेशाः पद् दत् नस् मास् हृद् निश् असन् योषन् दोषन् यकन् शकन् उदन् आसन् एतेषां सर्वेषामपि समाहार द्वन्द्वः। शश् प्रभृतिषु शश् प्रभृतिः येषां तद्गुण संविज्ञान बहुव्रीहिः पदादिभिः अर्थतः वर्णतश्च स्वानुरूपाः स्थानिनः अत्र आक्षिप्यन्ते। स्थानि निर्देशः न कृतः, परन्तु स्थानिनः आक्षिप्यन्ते इति प्राचीनाः वदन्ति। स्थानिनः पद पाद दत् दंत एवं नासिका मासा हृदय निशा असृज यूष दोष यकृत् शकृत् उदक आस्य एते सर्वे स्थानिनः आक्षिप्यन्ते वर्णतः अर्थतश्च स्वानुरूपाः इति प्राचीनानां मतम्। अत्र अनुदात्तस्य चर्दुपधस्यान्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इति पदम् अनुवर्तते। एवञ्च एते आदेशाः विकल्पेन विधीयन्ते। वैकल्पिकत्वात् आस्ये तुल्यः पादेन उपहतं मासेन पूर्वस्य इत्यादि भाष्य प्रयोगाः संगच्छन्ते। आस्ये पादेन नो चेत् यदि आदेशः नित्यः स्यात् तर्हि आस्य पाद मास एवं रीत्या स्थानि प्रयोगः असंगतः स्यात्। हृदयस्य प्रिय सौत्र प्रयोगः हृदय इति एते उपपद्यन्ते। तदनुवृत्तिः न स्यात् तर्हि पदाद्यादेशानां नित्यत्वात् एतेषां प्रयोगानां अनुपपत्तिः। अत्र आक्षेपः क्रियते भवता किमुक्तम् अन्यतरस्याम् इति पदम् अनुवर्तते इत्युक्तं किल। यदि अन्यतरस्याम् इति पदम् अनुवर्तेत तर्हि उत्तरसूत्रेऽपि
कुत्र उत्तरसूत्रं ये च तद्धिते तत्रापि तस्य अनुवृत्तिः भवेत्। तर्हि का वा हानिः? तर्हि तत्सूत्रस्थ ये च तद्धिते तत्सूत्रस्थ वार्तिकं वर्तते वाकेशेषु वाग्रहणम् अनर्थकं ये च तद्धिते तत्र वा इति अस्ति तर्हि तत्सूत्रस्थ वार्तिकेऽपि वा वर्तते इत्युक्तौ वाकेशेषु इति वार्तिकस्थं वाग्रहणं तात्पर्यग्राहकं किं ये च तद्धिते इति सूत्रेऽपि वाग्रहणं नैव सम्बध्यते इति। एतत् सर्वं प्राचीनानां मतं। परे तु किं वदन्ति पदादीनि प्रकृत्यन्तराणि। अत्र पदादयः आदेशाः न किन्तु पदादीनि प्रकृत्यन्तराणि स्वरितत्वाभावात् अन्यतरस्यामित्यस्य अनुवृत्तिः नास्ति। एवञ्च स्वरितत्वाभावादेव शीर्षश्छन्दसि इति सूत्रे शीर्षन् इति प्रकृत्यन्तरं द्रष्टव्यं। शीर्षः शीर्षन् इति शीर्षन् प्रकृत्यन्तरं द्रष्टव्यम्। आदेशत्वे हि छन्दसि शरशब्दस्य प्रयोगो न स्यात् इति स्पष्टतया उक्तम्। एवञ्च शीर्षन् शीर्ष शिरस् तत्र प्रकृत्यन्तरत्वेन अर्थात् अत्र किमुक्तम् आदेशत्वे हि शिरशब्दस्य प्रयोगो न स्यात् इति इत्युक्तत्वेन पदादीनि प्रकृत्यन्तराणि इति स्पष्टतया ज्ञायते। यदि शिरशब्दस्य शीर्षन् आदेशः तर्हि तस्य निश्चितया शीर्षन् इति प्रयोग एव स्यात् शिरस् इति प्रयोगः न स्यात्। अन्यतरस्यां ग्रहणानुवृत्तौ तद्भाष्यम् असङ्गतं स्यात्। कुतः? कदाचित् शिरस् कदाचित् शीर्षन्। अतः अन्यतरस्याम् इति पदस्य अत्र अनुवृत्तिः नास्ति। अत्र शङ्का क्रियते शीर्षन् इति प्रकृत्यन्तरमिति भवता उच्यते। तर्हि शीर्षश्छन्दसि इति सूत्रे शिरशब्दस्य अनुवृत्तिः न भवति। यदि न स्यात् तथा सति ये च तद्धिते इति सूत्रेऽपि तस्य अनुवृत्तिः नास्ति। तदभावेन तत्र स्थानिलाभः न भवेत् किल। कुत्र? ये च तद्धिते इति सूत्रे इति शङ्का कृता। तस्य समाधानमुच्यते ये च तद्धिते इति सूत्रे आदेशत्वाय शिरसः ग्रहणं तत्र अवश्यं कर्तव्यम्। एवञ्च तत्र दोषः नास्ति। किञ्च अन्यतरस्यां ग्रहणस्य यदि स्वरितत्वं तर्हि ये च तद्धिते इति सूत्रेऽपि अन्यतरस्याम् इत्यस्य अनुवृत्तिः स्यात्। तदानीं शीर्षन्या शिरस्था केशा इति रूपद्वयसिद्धौ वाकेशेषु इति वार्तिकं व्यर्थम्। सूत्रेणैव अन्यतरस्यां ग्रहणानुवृत्त्या रूपद्वयं सिद्ध्यति। एवञ्च शिरस्याः शीर्षन्याः रूपद्वयं सिद्ध्यति। सिद्धौ सत्यां वाकेशेषु इति वार्तिकं व्यर्थं स्यात्। अतः पदादीनि शशादि विषयानि प्रकृत्यन्तराणि इति सिद्धम्। मांस पृतनासानूनां मांस्पृत्स्नवो वाच्याः शशादो वा इति वार्तिकेऽपि प्रकृत्यन्तराणि एतानि। पदादीनाम् आदेशत्वं नास्ति। अतएव नस् पृथ् नासिका इत्यस्य नस् इति आदेशः नास्ति। यदि आदेशः तर्हि स्थानिवद्भावेन आबन्तत्वम् आदाय नसां पृताम् अत्र ह्रस्वनज्यापो नुट् नुट् प्रसज्येत। अतः प्रकृत्यन्तरम् एतत् नत् अयम् आदेशः। आदेशत्वे नसां पृताम् आबन्तत्वमादाय
అత్ర నుడాపత్తిః अन्यत्र యాడాదికం ప్రసజ్యేత అతః పదాదీని ప్రకృత్యంతరాణి ఇది సిద్ధాంతః. సుడనపుంసకస్య సుట్ అయం ప్రత్యాహారః నతు ఆగమః. కుతః? వ్యాఖ్యానాత్. కిం వ్యాఖ్యానం? సర్వనామస్థానే చ సంబుద్ధౌ అసంబుద్ధౌ ఇది పర్యుదాసః. సుతః యది ఆగమత్వం తర్హి సంబుద్ధేః సర్వనామస్థానత్వమేవ నాస్తి తర్హి అసంబుద్ధౌ ఇది పర్యుదాసః వ్యర్థః స్యాత్. సుడనపుంసకస్య అనపుంసకస్య ఇది పర్యుదాసః లాఘవాత్. ప్రసజ్య ప్రతిషేధే సుట్ స్త్రీ పుంసయోః నపుంసకస్య న భవతి నామ సుట్ స్త్రీ పుంసయోః ఇది వక్తవ్యే అనపుంసకస్య ఇత్యుక్తం. తస్మాత్ కిం జ్ఞాయతే? క్వచిత్ అసమర్థ సమాసానామపి సాధుత్వం బోధ్యతే ఇత్యర్థః. యత్ర ప్రమాణం వర్తతే సౌత్ర ప్రయోగాః వర్తంతే భాష్య ప్రయోగాః వర్తంతే తత్ర అసమర్థ సమాసస్యాపి సాధుత్వం ఇది జ్ఞాయతే. స్వాదిశ్వసర్వనామస్థానే అసర్వనామస్థానే ఇది విశేషణాత్ సు ఇత్యనేన ప్రథమైకవచనస్య గ్రహణం నతు సప్తమీ బహువచనస్య. అసర్వనామస్థానే కథం బహవః వర్తంతే ఇత్యుక్తౌ సౌత్రం ఏకవచనం. స్వాదిషు ఆదిశబ్దేన వ్యాఖ్యానాత్ కబంతానాం గ్రహణం. సుపామేవ గ్రహణే సుప్సు ఇత్యేవ వదేత్. స్వాదిషు ఇది కిమర్థం? యచిభం యచి యచ్ ఇది సమాహార ద్వంద్వః. ద్వంద్వాత్ చుదుషహాంతాత్ ఇది టచ్ ప్రత్యయః భవతి కిల ఇత్యుక్తౌ సౌత్రత్వాత్ అత్ర టచ్ ప్రత్యయస్య ప్రాప్తిః నాస్తి. యది ఇతరేతరయోగ ద్వంద్వః తర్హి ద్వివచనాపత్తిః దోషః. అత్ర ఆక్షేపः క్రియతే దతః దత. అత్ర స్వాదిశ్వసర్వనామస్థానే తత్ర పదసంజ్ఞా వర్తతే. జస్త్వం జలాన్ జశోంతే జస్త్వం కుతో న భవతి ఇది ప్రశ్నः. తస్య సమాధానముచ్యతే పదత్వకార్య ప్రతిబంధ రూపే అశాస్త్రీయేపి కార్యే భసంజ్ఞా ప్రవర్తతే. అయమర్థః న పదాంత సూత్రే భాష్యే పూర్వముక్తం వేతస్వాన్ తసౌమత్వర్థే అనేన సూత్రేణ సాంతస్య భసంజ్ఞ పదత్వ ప్రతిబంధ ద్వారా రుత్వాభావాయ ఇది భాష్యే ఉక్తం. ఏవంచ అశాస్త్రీయేపి కార్యే భసంజ్ఞా ప్రవర్తతే. భసంజ్ఞయా పదసంజ్ఞాయాః బాధః. ఆకడారాదేకా సంజ్ఞా ఆంగ్ మర్యాదాయాం నతు అభివిధౌ. కోవార్థః అనయోః? వినా తేన ఇత్యుక్తౌ మర్యాదా, సహ తేన ఇత్యుక్తౌ అభివిధిః. యథా ఆ కాశీం వృష్టః దేవః కాశీం అభివ్యాప్య. యది మర్యాదా వినా ఏవం సహ అభివిధిః కాశీం అభివ్యాప్య నో చేత్ కాశీం వర్జయిత్వా ఇతి. ఆచార్థాత్ इति न्यासे आंग व्याप्त्यर्थकः न तु मर्यादार्थकः. समाहार द्वंद्व बहुव्रीहि संज्ञयोः समावेशापत्तिः. यदि मर्यादार्थकत्वं तर्हि अनयोः समावेशः स्यात्. आकडारादेका संज्ञा सूत्रे एकशब्दः उपात्तः तेन अवधारणं लभ्यते एवा इति. तदेव उक्तं वृत्तौ द्वयोः सावकाशयोः युगपत् एकत्र प्राप्तिः तदानीं या परा अनवकाशा भवति तदेव तत्र प्रवर्तते. किंच आकडारीय संज्ञासु यथोद्देश पक्ष एव. अतएव या परा अनवकाश इति परत्व व्यवस्था संगच्छते. यदि कार्यकाल पक्षः कार्यदेशे सर्वेषाम् उपस्थितिः तदानीं परत्व व्यवस्था न संगच्छेत. क्वचित् लिंगात् ज्ञापकाद्वा संज्ञाद्वय समावेशः. क्वचित् कुत्र भपद संज्ञाभ्याम् अंगस्य समावेश एव तत्र
पर्यायः नास्ति।